स्वामी परात्पर सुरपद्मं दिनेशं च गणेशं मङ्गलायनम् इति स्तोत्रं महापुण्यं विघ्नशोकं हरं परं या पठेत प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्ट विनाशाय पराय परमात्मने। लंबोदर महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रं धरं देवं विघ्नविहं विनाशनम्। ॐ रां ह्रीं ह्रूं ह्रें हेरंबाय नमो नमः। सर्वसिद्ध प्रदसित्वं सिद्धिबुद्धि प्रदो भव। चिन्तितार्थ प्रदस्सहि सतत मोदक प्रियः सिन्दुरारुण नेत्रच्च पूजितो वरदायक। इति गणपती स्तोत्रं यः पठितं भक्तिमान नरः तस्य देहच्च गेह च स्वयं लक्ष्मी न प्रमुच्यति। गणपती बाप्पा, मंगल मूर्ती।